नृसिंहदेव भगवान की जय, भक्त प्रवर प्रहलाद महाराज की जय, पतित पावन गुरु महाराज की जय, जगत गुरु श्रील प्रभुपाद की जय, अनंत कोटि वैष्णव वृंद की जय। श्री श्री ब्रह्मांड पुराणे उल्लिखित श्री नृसिंह कवचम स्तोत्रम्। अच्युत गोत्रस्य श्रील जयपताका स्वामी गुरु महाराज दृढ़ आरोग्य दीर्घायु सिद्धार्थे नृसिंह कवचम जपे विनियोग। ओम उग्रं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्मृत्यु नमाम्यहम्। नृसिंह कवचं वक्ष्ये प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वभद्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं बिभृतस्यं त्रिनयनं शरद इन्दुसमप्रभुं लक्षलिङ्गितवामङ्गं विभूतिभिरुपस्थितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवासनम् इन्द्रादिशूरमौलिष्ठस्फुरमाणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता च विनयात् स्तूयमानं मुदान्वितं सुहृत्कमलसम्भासं कृत्वा तु कवचं पठेत्। नृसिंह मे शिरः पातु लोकरक्षात्मसम्भव सर्वगोपीस्तम्भवास फलं मे रक्षतु धनिं नृसिंह मे दृशौ पातु सोमसूर्याग्निलोचन श्रुतिं मे पातु नृहरि मुनिवर्यस्तुतिप्रिय नासां मे सिंह नासस्तु मुखं लक्ष्मी मुखप्रिय सर्वविद्याधिप पातु नृसिंह रसनां मम भक्तं पातीन्दुवदनं सदा प्रह्लादवन्दित नृसिंह पातु मे कण्ठं स्कन्दौ भूतारनन्तकृत् दिव्यास्त्रशोभितभुजौ नृसिंह पातु मे भुजौ करौ मे देववरदौ नृसिंह पातु सर्वतः हृदयं योगी साध्यश्च निवासं पातु मे हरि मध्यं पातु हिरण्याक्ष वक्षकुक्षि विदारण नाभिं मे पातु नृहरि स्वानभि ब्रह्म संस्तुत ब्रह्माण्डकोटय कट्यां यशसौ पातु मे कटिं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक् उरुमनो भव पातु जानुनी नररूपधृक् जङ्घे पातु धराभार हर्तायसौ नृकेशरी सुरराज्यप्रद पातु पादौ मे नृहरीश्वर सहस्रशीर्षा पुरुष पातु मे सर्वशस्तनुं महग्रपूर्वतः पातु महावीराग्रजोऽग्नित महाविष्णु दक्षिणे तु महाज्वालस्तु निरृतौ पश्चिमे पातु सर्वेशो दिशि मे सर्वतोमुख नृसिंह पातु वायव्यं सौमं भूषणविग्रह ईशान्यं पातु भद्र मे सर्वमङ्गलदायक संसारभयतः पातु मृत्युर्मृत्युर्केसरी इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान् यः पठेत् नित्यं सर्वपापैः प्रमुच्यते पुत्रबन्धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोति असंशयम् सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूमि अन्तरिक्ष दिव्यानां ग्रहाणां विनिवारणं वृश्चिकोरगसम्भूतं विषापहरणं परं ब्रह्मराक्षसयक्षाणां दुरोत्सारणकारणं ऊर्जे वातालपत्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्धयो कर्मसिद्धय देवासुरमनुष्येषु स्वयं स्वयं एव जयं लभेत् एकसन्धं त्रिसन्धं वा यः पठेन्नियतो नरम् सर्वमङ्गलमङ्गल्यं भुक्तिं मुक्तिं च विन्दति द्वात्रिंशतिसहस्राणि पठेत् शुद्धात्मानं नृणां कवचस्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते अनेन मन्त्रराजेन कृत्वा वशाभिमन्त्रणं तिलकं विन्यसेत् यस्तु तस्य ग्रह भयं हरेत्। त्रिवारं जपमानसतो दत्यं वार्याभिमन्त्रश्च प्राशयत् यो नरो मन्त्रं नृसिंहध्यानमाचरेत् तस्य रोगा प्रणश्यति ये च सुकुक्षिसम्भवा किमत्र बहुनोक्तेन नृसिंहसदृशो भवेत्। मनसा चिन्तितं यत्तु स तच्छाप्नोति असंशयं गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हटन्तं रूपन्तं पयन्तं दिवि भुवि सेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं घूर्णयन्तं करनिकरशतदीपसिंहं नमामि। वीक्षन्तं घूर्णयन्तं करनिकरशतैर्दिव्यसिंहं नमामि। इति अच्युतगोत्रस्य श्रील जयपताका स्वामी दृढ आरोग्य सिद्धार्थे नृसिंह कवच जप फल निवेदनमस्तु। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। नृसिंहदेव भगवान की जय, भक्त प्रवर प्रहलाद महाराज की जय, अनंत कोटि वैष्णव वृंद की जय, पतित पावन गुरुदेव की जय, जगत गुरु श्रील प्रभुपाद की जय। गौर सीतानाथ प्रेमानंदे हरि हरि।